सहनावतु सहनौ भुनक्तु सहवीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांति। सर्वेभ्यो नमः। नमस्ते। सो फर्स्ट ऑफ ऑल थैंक यू वेरी मच। मेनी ऑफ यू हैव सबमिटेड ऑलमोस्ट 80 to 85% ऑफ यू हैव सबमिटेड द एनालिसिस ऑफ द श्लोकास दैट आर गिवन टू यू। एंड इन एडिशन व्हेन वी ask the volunteers to do the analysis of various remaining shlokas, more than almost 150 volunteers have registered so far as of today, and I am sure with these many volunteers the remaining 400 shlokas will also be analyzed within a week's time. Now today we are going to discuss what is a karaka and what is the relation between vibhakti and karaka. So from conceptual point of view, what is a karaka and how this karaka is realized in a language string. So when you see a sentence, what you see are the vibhaktis. From these vibhaktis, then how to go back to karakas. So these two aspects will be covered today. And then there are karaketara sambandhas also. So those karaketara sambandhas also we will be discussing. If not today, maybe on Fridays, in Friday's session. And then we will have a kind of dialogue between student and teachers related to these various sambandhas, how to decide them when a shloka is given and all that. And after that, we will tell you how to evaluate your work. So you will have some time to understand. So you will be understanding this whole process of analysis once again, and then go back and see whether whatever analysis you have done is correct or wrong. And there will be an opportunity to correct your own analysis also. And then you will be evaluating the other's work. So now over to Sanjeev. Sanjeev, aapki awaaz nahi aa rahi hai. Unmute kariye aapko. आवाज आ रही है मैम? हाँ, अब आ रही है। नमस्ते सर्वेभ्यः। यथा अम्बा महोदयः निर्दिष्टं तदनुगुणम् इदानीं वयम् अग्रे अनुसरामः। वाक्यविश्लेषणप्रसङ्गे कारकसम्बन्धानां ज्ञानं पुनः कारकसम्बन्धं पुनः तत्र विभक्तिः इति विषये इदानीं चर्चां कुर्मः। वस्तुतः अस्माभिः पूर्वमेव ज्ञातं कारकं किं भवति इति। सामान्येन तस्य कारकस्य परिभाषा प्रदत्ता वर्तते, करोति इति कारकं। किं करोति? क्रियां करोति, क्रियां निर्वर्तयति, क्रियां जनयति। वस्तुतः क्रियायां कश्चन तत्र स्वकीयं योगदानं यत् करोति तत् कारकम् इति वयं जानीमः। तर्हि कारकाणि कति सन्ति एतदपि वयं जानीमः। कर्ता, कर्म, करणं, सम्प्रदानम्, अपादानम्, अधिकरणम् इति षोडा कारकाणि भवन्ति इति वयं पूर्वं ज्ञातवन्तः एव। तदेव इदानीं कारकाणि सन्ति, विभक्तयः सन्ति, अनयोः सम्बन्धः कः, कस्मिन् कारके का वा विभक्तिः भवति, कारकस्य परिचय इति विषयानि क्रमशः वयम् अग्रे जानीमः। अग्रिमं किं भवति? अभिहितत्वम् इति कश्चन विशेषः अत्र वक्तव्यः भवति। तर्हि अभिहितम् इति पदस्य को वा अर्थः उच्यते? अभिहितम् इति उक्तम्, इत्युक्ते स्टेटेड् अथवा कथितम् अथवा निर्दिष्टम् इत्युक्ते स्पेसिफैड्।
इति अभिहितम इति पदस्य अर्थः। तर्हि अभिहितम इति वदति अभिहितम केन भवति, अभिहितम इति उक्तम किञ्चित् उच्यते, तर्हि केन उच्यते, कः वदति तत्र इति आकांक्षां पूरयति। अभिधानं तु तिङ् कृत् तद्धित समासैः भवति। इत्युक्ते तिङ् इति कश्चन प्रत्ययः, अस्मिन् प्रत्ययस्य विषये वयं सर्वेपि जानीमः। एवमेव कृत् इति प्रत्ययः, तद्धिता इति प्रत्ययः, समास इति कश्चन, एतैः अभिधानं भवति। इत्युक्ते एते तिङ् प्रत्ययाः किमपि वदन्ति, कृत् प्रत्ययात् वदन्ति इति एतैः अभिधानं क्रियते इति सामान्यः अर्थः। तर्हि इदा उदाहरणार्थम् अग्रे वयम् एकम् उदाहरणं स्वीकृत्य अभिधानं कथं भवति इति ज्ञातुं प्रयत्नं करोमि। अत्र एकं वाक्यमस्ति, रामः ग्रामं गच्छति। तर्हि गच्छति इति पदस्य वयं यदि पदविश्लेषणं पश्यामः चेत् किं ज्ञायते, गमिति धातुः तत्र लट् लकारः प्रथमपुरुष एकवचनमिति पदस्य विश्लेषणं मास् एनालिसिस् भवति। तर्हि अत्र प्रत्ययः कः वर्तते, तिङ् इति कश्चन प्रत्ययः, तद् तिङ् प्रत्ययः, तिङ् प्रत्ययेन अभिधानं भवति इति उच्यते। तर्हि तिङ् प्रत्ययः वदति किं, प्रथमं पदम् अभिदधति, अत्र रामः इति पदमस्ति खलु, रामपदम् अभिदधति। अत एव वयमत्र द्रष्टुं शक्नुमः तिङ् इति प्रत्ययस्य विश्लेषणे किमस्ति, प्रथमपुरुष एकवचनम् इति। तर्हि एतेन एतया क्रियापदेन यत् एतेन क्रियापदेन यद् उच्यते तत्रापि सा एव विभक्तिः तदेव वचनं भवति। तर्हि अत्र प्रथमा विभक्तिः अस्ति, तर्हि रामः इत्यत्रापि प्रथमा विभक्तिः, गच्छति इति एकवचनं, रामः इत्यत्रापि एकवचनम्। तर्हि अनयो मध्ये यः लिङ्गविभक्तिवचनानां यत्र सारूपता वर्तते तत् अभिहितकारणेन भवति। अभिहितम् इत्युक्ते उच्यते, क्रियापदेन एतत् पदम् उच्यते इति अर्थः। तर्हि यदा अभिधानं भवति तदा तत्र पदे का विभक्तिः भवति, प्रथमा विभक्तिः भवति। एतत् यत् कथमुच्यते, अत्र कश्चन नियमः वर्तते, अभिहिते प्रथमा विभक्तिः भवति। अभिहितं यदा भवति तदा प्रथमा विभक्तेः प्रयोगः करणीयः इति अर्थः। तर्हि अभिहितं तु एतै भवति इति ज्ञातव्यम्, अत्र तिङ् पदेन अभिहितं जातमिति ज्ञायते। उदाहरणार्थम् इदानीम् अहं किं करोमि, कृत् इति प्रत्ययः अस्ति खलु, कृत् प्रत्यान्तेन पदेन अभिधानं कथं भवति इति पश्यामः। रामः सञ्जीव एक मिनट, आई जस्ट वॉन्ट टू मेक फ्यू थिंग्स क्लियर। ओके, सो हियर रामः ग्रामं गच्छति, दिस इज द सेंटेंस। सी, बिकॉज यू वेर स्पीकिंग ओनली इन संस्कृत, मे बी आई विल जस्ट समराइज इट इन इंग्लिश। ओके, सो इन रामः ग्रामं गच्छति यू हैव गम धातु एंड ती प्रत्यय इज देयर। सो दिस ती प्रत्यय, this tells you that it is in prathama purusha and ekavachanam. Okay, so just by looking at the verb gacchati we know that the activity is being done by a person who is prathama purusha. That means it's not you and me, but it is somebody else than you and I. That is the prathama purusha. So and that person is singular. The vibhakti is in ekavachanam, so it is one person. So and then there is this another information given by told by Sanjeev, abhihite prathama vibhakti bhavati. So the one which is abhihita, so gacchati, already it is expressed who is going. Who is going? It is the first person, the third person singular. The one who is going is in third person and singular. So this information is there. So now whoever is the person, that person, so here
the person is Rama. It will get Prathama Vibhakti. And therefore you have Ramaha. So there is an agreement between Ramaha and Gacchati. Rama is in Prathama Purusha Ekvachanam and Gacchati also is in Prathama Purusha Ekvachanam. Linga is not important here. It can be Sita, Sita Gramam Gacchati, Ramaha Gramam Gacchati. The Linga is not reflected. Only the Purusha Vachana is reflected. Okay, so now you can go ahead. Sanjeev. धन्यवाद महोदय इदानीं तिङ् प्रत्ययविषये चर्चा जाता कृत् प्रत्ययम् अधिकृत्य चर्चां कुर्मः अत्र गच्छति इति पदस्य स्थाने तिङन्तस्य स्थाने अहं कृदन्तं पदं प्रयोगं करोमि तर्हि गमधातुः तत्र सवतु प्रत्ययं योजयित्वा भूतकाले कः प्रयोगः भवति गतवान् इति भवति गच्छति इत्यस्य भूतकालप्रयोगे यदा सवतु प्रत्ययस्य प्रयोगः भवति गतवान् इति भवति तर्हि किं वाक्यं किं भवति रामः ग्रामं गतवान् इति भवति तर्हि गतवान् इति पदेपि किं भवति प्रथमपुरुष एकवचनं पुल्लिङ्गं तत्र रामः गतवान् इति अनयोः पदयोः मध्ये तत्र अविहितत्वात् अविहितेन कारणेन राम इत्यत्र प्रथमाविभक्तिः भवति एवमेव यदि स्त्रीलिङ्गे पदं स्वीकुर्मः राम इति स्थाने यदि सीता इति पदस्य प्रयोगं क्रियते तर्हि वाक्यं किं भवति सीता ग्रामं गतवती गतवान् इति न भवति यतोहि गतवती इति भवति अत्र गतवती इति क्रियापदेन किं पदम् उच्यते सीता इति उच्यते तर्हि सीता इति पदं पुल्लिङ्ग स्त्रीलिङ्गे वर्तते कथं गतवती इति क्रिया अपि क्रियां वर्तते अनयोः सीता गतवती इति पदयोः मध्ये तत्र अभिहितत्वं वर्तते अभिहितेन कारणेन सीता इत्यत्र प्रथमाविभक्ति अत्र कृत् प्रत्ययेन अभिधानं गच्छति इत्यत्र तिङ् प्रत्ययेन अभिधानम् अभिहितत्वात् कर्तापदं यद्भवति कर्तृपदं यद्भवति तत्र प्रथमाविभक्तिं वयं द्रष्टुं शक्नुमः इदानीम् अन्यदेकं वाक्यम् अधस्ताद् वर्तते कर्म अभिहितम् इदानीं कर्तृपदस्य उदाहरणानि दृष्टानि इदानीं कर्मपदस्य उदाहरणानि अनुशीलयामः कर्मणि प्रयोगे एतदेव वाक्यं यदि कर्मणि प्रयोगे पासिव् कन्स्ट्रक्षन् मध्ये यदि पश्यामः तर्हि वाक्यं किं भवति रामेण रामः गम्यते तर्हि गम्यते इति क्रियापदं तर्हि गम्यते इति क्रियापदेन किं निर्दिश्यते सम्बन्धः कस्य पदस्य भवति रामेण उत ग्राम ग्राम इति पदस्य यतोहि गम्यते इति क्रिया कर्मणि प्रयोगे वर्तते तर्हि यदि क्रिया कर्मणि प्रयोगे भवति तर्हि एतया क्रियया कर्मपदम् अभिधीयते गम्यते किं सः ग्रामः गम्यते अत्र रामपदेन सह सम्बन्धः न भवति सम्बन्धः केन भवति कर्मपदेन सह भवति अतः कर्मपदे प्रथमाविभक्तिः वर्तते यतोहि अनेन पदेन एतत् कर्मपदम् अभिहितं कथितम् इति कारणेन तर्हि यत्र कथनं भवति तत्र प्रथमाविभक्तिः इति नियमः अभिहिते प्रथमा विभक्तिः भवति अत्र क्रियया कर्म अभिहितम् अतः ग्राम इत्यत्र प्रथमाविभक्तिः पुनः रामेण इत्यत्र किं तो रामेण एतेन क्रियया सह सम्बन्धः नास्ति सम्बन्धः केवलं ग्राम इति पदेन सह एव अस्ति अतः राम इति पदम् अनभिहितम् इति उच्यते अत्र पूर्वतनं वाक्यं भवति रामः ग्रामं गच्छति इत्यत्र राम इति पदं किम् अभिहितं केन क्रियापदेन अभिहितम् अस्मिन् वाक्ये रामेण ग्रामः गम्यते इत्यत्र रामेण इति पदम् अनभिहितम् यतोहि क्रियापदेन ग्रामः अभिधीयते ग्रामः उच्यते न तु रामेण अतः अत्र तु अभिहितं कर्तृपदम् अत्र अनभिहितं कर्तृपदम् तर्हि एतावत् एकमेव नियमम् अस्माभिः ज्ञातं यत् यदा अभिधानं भवति तस्मिन् पदे प्रथमा भवति तर्हि अभिधानं कर्तृपदस्यापि भवति कर्मपदस्यापि भवति यदा कर्ता अभिधीयते कर्तरि प्रथमा यदा कर्म अभिधीयते कर्मणि प्रथम इति एतेन एकेन नियमेन वाक्यानां विश्लेषणं दृष्टं तर्हि
अग्रे पश्यामः केन आधारेण एतद् भवति। एकम् उदाहरणम् अस्माभिः नियमं किम् अभिहिते प्रथमा भवति, परन्तु यदा अभिधानं न भवति तदा किं भवति? तदर्थं पाणिनिना कानिचन सूत्राणि प्रदत्तानि, एतेषां सूत्राणाम् आधारेण तत्र सा विभक्तिः भवति। तर्हि उदाहरणार्थं पश्यामः कर्मणि द्वितीया इति सूत्रम्। तो संजीव, संजीव पीछे वाला, हाँ यस, सो आई विल जस्ट समराइज दिस। सो अर्लियर वी सॉ दैट इन द सेंटेंस गच्छति, दिस इज अ कर्तरी प्रयोग एंड द विभक्ति तिप् प्रत्यय इज टेलिंग यू अबाउट द कर्ता। सो कर्ता इज इन प्रथम पुरुष एकवचनम, दिस इज वॉट वी नो from gacchati, and when something is already expressed, so karta is already expressed by this. Now what is meant by karta is expressed? The properties of karta we know, we do not know whether it is Rama, Shyama or Mohana, but we know that it is a third person and it is single person, not many persons. So this much information is expressed by this vibhakti ti. Now, if we take the krut pratyaya, in krut pratyaya, it's not the purusha, but linga and vachana is expressed. So, if you take the tavatu pratyaya, then Ramaha gatavan. So, you have this gatavan, which is again in prathama vibhakti, and Ramaha also prathama vibhakti. And both of them are in pullinga. If it is Sita, then you have Sita Gatavati. So it is the linga and vibhakti which are expressed here in krut pratyaya. There is an agreement actually. And both of them are in prathama. The Gatavan or Gatavati is in prathama. And what is expressed is pullinga and ekavachana. And it can be सा गतवती, अहम गतवती इज ऑल्सो पॉसिबल, राइट? सो पुरुष इन्फॉर्मेशन इज नॉट देयर, देयर इज ओनली लिंग एंड वचन इन्फॉर्मेशन इन इन दिस कृत प्रत्यय, वेर एज इन थिंग प्रत्यय पुरुष एंड वचन इन्फॉर्मेशन इज देयर, देयर इज नो लिंग इन्फॉर्मेशन। नाउ व्हेन इट कम्स टू कर्मणि प्रयोग, then in karmani prayoga the vibhakti pratyate, that is thing pratyate, expresses karma. And what is meant by it expresses karma? It tells us that karma is in prathama purusha ekavachanam. So we have now, it can be either grama, or if it is khad dhatu, then it can be phala. So depending on what is the verb and what is the karma for it, that karma will take prathama vibhakti. Why prathama vibhakti? Because abhihite prathama vibhakti. So whatever is abhihita, in kartari prayoga karta is abhihita, in karmani prayoga karma is abhihita, that will get prathama vibhakti. Now what about the remaining? So in the kartari prayoga, what will be the vibhakti for karma? In karmani prayoga, what will be the vibhakti for karta? For that, Panini has given now rules. So go ahead. Dhanyavada. Tarhi uda sutrani santi anabhihite karmani dvitiya. Iti idanim etat sutram anushilaya. Karmani dvitiya bhavati iti padasya adhyahara karani. यदा कर्म कारकं भवति तत्र द्वितीया विभक्तिः भवति इति अर्थः, परन्तु सर्वत्र वा न एतद् अनुवर्तते। किम् अनभिहिते, तर्हि एतस्य विशेषणं भवति अनभिहिते कर्मणि द्वितीया भवति इति सूत्रस्य अर्थः। तर्हि अत्र पश्यन्तु, अस्मिन् वाक्येपि ग्राम इति कर्मपदम्, अस्मिन् वाक्येपि ग्राम इति कर्मपदम्, उभयमपि कर्म, परंतु उभयत्र भिन्ना भिन्ना विभक्ति है। अरे सूत्रे ने किम उक्तम्? यथा कर्मपदम् अनभिहितं भवति,
तदा एव द्वितीया विभक्ति। तर्हि अस्मिन् वाक्ये कर्तरि प्रयोगे क्रियया कर्ता उच्यते, तर्हि कर्म किं भवति? अनभिहितं भवति। कर्तरि प्रयोगे सर्वदा कर्मपदम् अनभिहितं भवति क्रियापदेन। तर्हि एतत् कर्मपदम् अस्ति, अन्यच्च अनभिहितम् अस्ति। अत एव अनभिहिते कर्मणि द्वितीया इति नियमेन अत्र ग्राम इति पदे द्वितीया विभक्ति। अत्र किमपि ग्राम इति पदमस्ति, कर्मपदमेव, परन्तु अभिहितं केन? गम्यते इति क्रियापदेन। क्रियापदेन अभिहितम् अस्ति कर्म, अभिहिते प्रथमा भवति इति नियमेन प्रथमा एव विभक्ति। तर्हि अत्र कर्मणि द्वितीया इति द्वितीया विभक्ते प्रयोगः कुत्र करणीया? यत्र अभिहितं नास्ति, अनभिहिते एव कर्मणि द्वितीया इति अर्थः। तर्हि एतस्य सूत्रस्य अर्थं ज्ञातवान्। अग्रे अनुसराम, अग्रिमं सूत्रं वर्तते कर्तृकरणयोः तृतीया। कर्तृकरणयोः इति कर्ता इति एकं पदं, करणम् इति अपरं पदम्। अनयोः का विभक्ति भवति? तृतीया भवति। इत्युक्ते कर्तरि तृतीया भवति अथवा करणे तृतीया भवति इत्यर्थः। अत्रापि किम्? अनभिहिते इति आगच्छति, सर्वत्र अनभिहिते इति योजनीयं। तर्हि सूत्रस्य अर्थः किमिति? अनभिहिते कर्तरि तृतीया भवति। कर्तृपदं यदा अनभिहितं भवति तदा एव तत्र तृतीया विभक्ति। तर्हि अत्र पश्यन्तु, रामेण ग्रामः गम्यते इति वाक्ये गम्यते इति क्रियया ग्रामः इति पदम् उक्तम्, अभिहितं। तर्हि रामेण इति पदं क्रियया अनभिहितम्। एतत् कर्तृपदं वर्तते, पुनः कीदृशं वर्तते? अनभिहितं वर्तते, क्रिया सह सम्बद्धं नास्ति, क्रिया उक्तं नास्ति, कथितं नास्ति। अतः एतत् पदं किम्? अनभिहितं वर्तते, कर्तृपदं वर्तते, अतः अनभिहिते कर्तरि तृतीया इति नियमेन अत्र तृतीया विभक्तेः प्रयोगः। रामेण ग्रामः गम्यते। पुनः अत्र का वार्ता? रामः ग्रामं गच्छति इति, राम इति कर्तृपदं, तर्हि कर्तृकरणयोः तृतीया इति कर्तरि तृतीया विभक्ति कुतो न जाता इत्युक्ते, कर्तृपदं वर्तते सत्यं, परन्तु एतत् पदम् अभिहितम् अस्ति। गच्छति इति क्रियया अभिहितं कर्तृपदं, तर्हि अभिहितं कर्तृपदम् इति कारणेन अभिहिते प्रथमा इति प्रथमा। तर्हि इदानीं वयं ज्ञातवन्तः, कर्मणि द्वितीया भवति अनभिहिते, कर्तरि तृतीया भवति अनभिहिते, परन्तु यदा अभिधानं भवति तदा तु प्रथमा एव इति ज्ञातम्। एवमेव करणं भवति तर्हि तत्रापि तृतीया। चतुर्थी सम्प्रदाने इति एकं सूत्रं, सम्प्रदाने चतुर्थी भवति। अपादानं भवति तर्हि तत्र पञ्चमी भवति, अधिकरणं भवति तर्हि तत्र सप्तमी भवति इति सूत्राणाम् अर्थः। एतेषां सूत्राणाम् उदाहरणानि अग्रे वयं पश्यामः। अग्रे इदानीं कर्तृविषये किञ्चित् अधिकं ज्ञानम् अस्माभिः प्राप्तव्यं वर्तते। तर्हि कर्ता किं भवति? एजेण्ट् भवति। तस्य कर्तृपदस्य परिभाषा का वर्तते? स्वतन्त्रः कर्ता इति पाणिनिना तत्र सूत्रं प्रदत्तं, क्रियानिर्वृत्तौ, यत् स्वतन्त्रेण विवक्षितं भवति। क्रियाया जनने तत्र स्वातन्त्र्यं यस्य भवति तत्पदं कर्ता इति भवति इति सामान्येन अर्थः। तर्हि उदाहरणमस्ति, शिष्यः पठति इति पठनम् इति काचन क्रिया, अस्य क्रियानिर्वृत्तौ शिष्यः स्वतन्त्ररूपेण विवक्षितः, अतः शिष्य इति पदस्य कर्ता इति संज्ञा। क्रियया पठति इति क्रियया अभिहितम् इति कारणेन अतः प्रथमाविभक्तेः प्रयोगः इति सामान्यः। तस्यैव कर्तुः प्रभेदः भवन्ति, एकः अस्ति भेदः प्रयोजककर्ता, अपरः प्रयोज्यकर्ता इति, पासिटिव् एजेण्ट् अण्ड् पासिटिव्। पासिटिव् इति किं भवति? प्रयोजक इति किं? प्रेरकः इत्यर्थः। सामान्येन यः कर्ता वर्तते तस्य यः प्रेरकः भवति सः प्रयोजककर्ता इति उच्यते। पाणिनेः नियमानुसारं यदि परिशीलयामः
सूत्रमस्ति तत् प्रयोजको हेतुश्च तत् प्रयोजकः तस्य स्वतंत्रः कर्तुः कर्तुः प्रयोजकः कर्ता यः वर्तते तस्य यः प्रेरणां करोति प्रेरकः किमुच्यते प्रयोजकः इत्युच्यते तर्हि उदाहरणेन अत्र शिष्यः पठति एनं कश्चन प्रेरयति कः प्रेरयति गुरुः प्रेरयति एवं पठनीयम् एतत् पठतु इति क्रमशः तत्र प्रेरणां कश्चन प्रददाति सः प्रेरकः कः अस्ति गुरुः अस्ति गुरुः इत्यस्यैव प्रयोजककर्ता इति अत्र नामकरणं कर्ता वर्तते परन्तु कीदृशः कर्ता प्रेरकः प्रयोजकः तर्हि गुरुः पाठयति तर्हि सर्वत्र यदा णिजन्तप्रयोगः भवति णिच् प्रत्ययान्तानां प्रयोगः भवति तदा एव वयं प्रयोजककर्ता इति पदस्य प्रयोगं द्रष्टुं शक्नुमः तो गुरुः पाठयति तो गुरुः इति प्रयोजककर्ता इति अत्रापि अभिहितत्वात् तस्माद्विभक्ते प्रयोगः अनन्तरं प्रयोजककर्ता इत्यस्ति यदा कश्चन प्रेरयति सः प्रयोजकः स्वयं प्रेरणां प्राप्य कर्मणि निरतः भवति सः प्रयोजककर्ता यत्र किं गुरुः शिष्यं पाठयति इति वाक्ये गुरुः अस्ति प्रेरकः प्रेरणां ददाति प्रेरणां कः प्राप्नोति शिष्यः प्रेरणां प्राप्नोति अतः शिष्यस्य अत्र प्रयोज्यकर्ता इति नामकरणं तर्हि शिष्यः प्रयोज्यकर्ता पाठयति इति क्रियापदं तर्हि अत्र एकः वर्तते किं जातवन्तः कर्तुः भेदाः सन्ति एकः प्रयोजकर्ता इति अपरः प्रयोज्यकर्ता प्रेरकः प्रयोजक प्रयोज्यः अनन्तरं कर्तानन्तरम् अन्यकारकम् आगच्छति कर्म इति तस्य आङ्ग्ले तर्हि वर्तते कर्तुरीत्यं कर्म यः कर्ता भवति ईप्सितमं यः कर्ता यत् यत् वस्तु प्राप्यमपि वर्तते सामान्येन तस्य कर्मस्यापि भेदद्वयम् इदानीं वयं पश्यामः अत्र प्रथमं किमस्ति मुख्यकर्म डैरेक्ट् आब्जेक्ट् द्वितीयं वर्तते गौणकर्म इण्डैरेक्ट् आब्जेक्ट् उदाहरणवाक्यं वर्तते मुख्यकर्मणा देवदत्तः अजां ग्रामं नयति देवदत्तः नयति नयति इति क्रियापदेन देवदत्तः उक्तः तर्हि देवदत्तकर्ता तत्र कस्माभिभक्ति अनन्तरं पदद्वयमस्ति अजां नयति ग्रामं नयति नयति इति क्रियायाः पदद्वयमस्ति तत् किं कर्म इति किं नयति कां नयति अजां नयति कुत्र नयति ग्रामं नयति ग्रामम् इति अपि कर्मपदम् अजा इति अपि कर्मपदम् उभयमपि कर्म तर्हि उभयोः अपि भेदः अस्ति वा अस्ति तर्हि यदा कर्मद्वयं भवति वाक्ये यदा कदापि कर्मद्वयं प्रयुज्यते तत्र एकं मुख्यं भवति मुख्यं कर्म भवति अपरं किं गौणं कर्म भवति तर्हि अत्र अजा किं वर्तते मुख्यरूपेण विवक्षितः अजां नयति तस्य देवदत्तस्य ईप्सिततमं किमिच्छति अजाम् इच्छति अनन्तरं ग्रामम् अपि इच्छति परन्तु मुख्यरूपेण अजाम् इच्छति अनन्तरं तस्य ग्रामं प्रति नयति अनन्तरं ग्रामस्य इच्छा भवति तर्हि अत्र अजा इत्यस्य मुख्यकर्म इति नाम ग्राम इत्यस्य गौणकर्म इति नाम तर्हि मुख्यकर्मरूपेण अजा इति मार्जितं तदेव गौणकर्मेण ग्रामं गौणकर्म तर्हि एतद् मुख्यकर्म गौणकर्म इति व्यवहारः कुत्र कुत्र सर्वत्र भवति वा प्रत्येकस्मिन् वाक्ये अपि कर्मद्वयं भवितुमर्हति वा इति नास्ति तत्र केचन धातवाः परिगणितास्सन्ति
अत्र अधस्तात् वयं द्रष्टुं शक्नुमः विकर्मकधातवः तेषां विभागद्वयं तत्र कल्पितं विकर्मकद्वितीयमिति तत्र दण्ड रुचि इति सङ्कलनं प्रथम विभागे प्रकल्पितम् अनन्तरं एतेषां धातूनां प्रयोगे एव तत्र कर्म वयं द्रष्टुं शक्नुमः यदि उदाहरणं वयं पश्यामः तर्हि अत्र याचते इति यजात् धातु तर्हि अस्य प्रयोगमिति भिक्तः राजानं धनं याचते भिक्षुकः भिक्षुकः अनन्तरं राजानं याचते धनं याचते तर्हि राजानमिति पदं धनि उभयं पदं वर्तते उभयमपि याचते इति पदस्य कर्मपदे तर्हि कतरप्रधानं कतरद्रोणं याचकस्य कृते प्रधानं किमस्ति राजा वा धनं वा धनप्रधानं प्रति गच्छतः परन्तु धनापेक्षया गौणः प्रधानं तु धनं यदि धनस्य आवश्यकता नास्ति तर्हि तत्र न गच्छति तर्हि धनं प्रदानं कर्म राजा गौणम् इति एतेषां धातूनां प्रयोगे यत्र कुत्रापि पदद्वयं भवति तर्हि एकं प्रधानं भवति अपरं गौणं भवति इति अस्माभिः ज्ञातव्यं तर्हि एतद् मुख्यकर्म गौणकर्मस्य विभागः प्रसङ्गवशादेव अत्र चर्यते वाक्यकर्म इति कश्चन सम्बन्धः सेण्टेन्स् आग्मेन्टेड् एतस्य वाक्यं पश्यामः अहं गच्छामि रामः अवदत् मुख्यं वाक्यं किमस्ति अत्र रामः अवदत् इति मुख्यं वाक्यं रामः वदति किमपि किं वदति रामः किम् अवदत् इति यदि आकाङ्क्षा भवति तर्हि अस्याः आकाङ्क्षायाः उपशमनं केन भवति अहं गच्छामि इति एतत् सर्वं एतस्य वाक्यस्य या आकाङ्क्षा रामः किम् अवदत् इति किं रूपया कर्मणा आकाङ्क्षा आसीत् ताम् आकाङ्क्षाम् एतत् वाक्यं पूरयति अहं गच्छामि इति एतदेकं वाक्यं वर्तते एतद् वाक्यम् अपरवाक्यस्य इत्युक्ते रामः अवदत् इति वाक्यस्य या कर्म आकाङ्क्षा आसीत् ताम् आकाङ्क्षां पूरयति तर्हि वस्तुतः केवलं न कर्म परन्तु किं वाक्यकर्म इति तस्य नाम वाक्यकर्मस्य यदा वाक्ये वाक्यकर्मण परिज्ञानं भवति तदा इति अव्ययस्य सर्वदा प्रयोगः भवति तत्र सर्वदा अस्माभिः किम् इति पदस्य वाक्यकर्मद्योतक इति वयं सङ्केतं कुर्मः यदा अस्माभिः श्लोकानां विश्लेषणं क्रियते स्म प्रोजेक्ट् मध्ये बहूनि श्लोकानि तत्र इति पदेन सह सम्बद्धानि आसन् तत्र सर्वदा यदि विश्लेषणप्रसङ्गे बहुभिः उक्तम् इति पदस्य अङ्कनं कथं करणीयम् तर्हि इति एतत् पदं द्योतकं वर्तते तस्य वाक्यकर्मणः द्योतकम् एतद् वाक्यकर्म द्योतकम् एतद् अपरं तर्हि अस्य अङ्कनं कथम् इति अग्रे उदाहरणपुरस्सरं वयं पश्यामः अस्मिन् प्रसङ्गे कर्म किमस्ति कर्मणा प्रभेदं किमस्ति पुनः वाक्यकर्म किमस्ति तत्र मुख्यकर्म गौणकर्मविषये अस्माभिः परिज्ञानं जातम् अन्ते कर्ता कर्म इति उभयं स्वीकृत्य एतावता अस्माभिः अधिगतं तत्र कर्तरि विभक्तिः भवति कर्मणि का विभक्तिः भवति इति अत्र साररूपेण अत्र तस्य एकवारं विश्लेषणं पुनः अत्र पश्यामः कर्ता इति कश्चन कारकं कर्म इति अपरं कारकं केवलं एतावता कर्ता कर्मविषयम् अधिकृत्य एतद्वयमेव अत्र प्रदर्शयति तर्हि यदि कर्तरिप्रयोगः अस्ति इति ज्ञायता प्रयोगः कीदृशः अस्ति कर्तरिप्रयोगः कर्तरिप्रयोगे तत्र कर्तरि का विभक्ति कर्मणि का विभक्ति पश्यति रामः तिष्ठति इति वाक्यं तर्हि कर्तरिका
कर्मा कर्म नास्ति किमर्थ नास्ति यतो हि तिष्ठति इति पदं कीदृशं वर्तते कर्मक वर्तते तर्हि सकर्मक अकर्मक इति इदानीं भेदविषये अस्माकं जिज्ञासा किमिदं सकर्मकम् अकर्मकम् इति तर्हि सामान्येन अत्र उच्यते धातोः यत्र कर्मणः आकांक्षा भवति इत्युक्ते धातुना कर्मपदं यत्र युज्यते तत् किं भवति सकर्मकः भवति यत्र धातोः कर्मणः आकांक्षा एव न भवति सः धातुः किं भवति अकर्मकः भवति तर्हि इदानीं पश्यन्तु तिष्ठति इति सा धातु सा धातोः कर्मणः आकांक्षा सर्वदा न भवति अतः एषः धातुः अकर्मकः अकर्मकधातूनां प्रयोगे कर्तरि प्रथमं कर्मास्तु नास्ति परन्तु यदा सकर्मकधातुः भवति गम् इति धातु तर्हि गम् धातोः आकांक्षा भवति गच्छति तु कुत्र गच्छति किञ्चित् कर्मपदं स्यादेव तर्हि यत्र सकर्मकधातूनां प्रयोगे कर्तरि का विभक्ति भवति प्रथमा कर्मणि का भवति द्वितीया मुख्यकर्मगौणकर्मस्य विभागः न भवति यतोहि मुख्यकर्मगौणकर्म कर्तव्यम् अस्माभिः पूर्वमेव तत्र केवलं कर्म इत्येव कर्मणि विकर्मकधातुः भवति पश्यन्तु प्रणीति इति कर्मकधातुः तदा मुख्यकर्म इति गौणकर्माद्य तर्हि मुख्यकर्म गौणकैकापि वर्तते द्वितीया तर्हि उभयमपि कर्मपदम् अन्यच्च क्रियापदेन नयति इति क्रियापदेन अनभिहिते अममपि अनभिहितम् अजाम् अनभिहितं तर्हि अनभिहिते उभयत्रापि कर्मणि विद्यादिति कर्तरि प्रथमा मुख्यकर्मणि द्वितीया गौणकर्मणि च इति कर्तरि प्रयोगे इदानीं प्रयोगं एव कर्तृपदं यदा अनभिहितं भवति तदा किं भवति कर्तरि तृतीया भवति एवमेव रामेण ग्रामः गम्यते अत्र किमस्ति कर्तरि तृतीया कर्मणि का विभक्तिः प्रथमा विभक्तिः यतोहि क्रियया कर्मपद अभिहितम् अभिहिते प्रथमा अनभिहिते कर्मणि तृतीया अग्रे द्विकर्मकधातूनां कश्चन विशेषः अत्र पश्यति रामेण गौः दुग्धं दृश्यते तत्र राम इति कर्तृपदं क्रिया अनभिहितं कारणेन तृतीया विभक्ति कर्तरि तृतीया अत्र कर्मपदम् उभयमस्ति गौ अपि अस्ति दुग्धमपि अस्ति गौ अपि कर्म दुग्धमपि कर्म तर्हि क्रिया अभिहितं कर्म भवति कर्मणि कारके अभिहितं किं भवति कर्म भवति अत्र उभयमपि अस्ति उभयोः कतरत् तत्र कतरत् पदं प्रथमा विभक्तौ स्यात् इति जिज्ञासा भवति तत्र नियम उच्यते यदि अत्र पूर्वमेव अस्मादेकवारं सूचितं द्विकर्मकधातूनां विधा विभागः द्विकर्मपदुः याच् पच् दण्ड् इति तेषां द्वादशधातूनां यदा द्विकर्मकवन् प्रकारे धातवः भवन्ति तत्र किं करणीयं तत्र गौणकर्मणि प्रथमा भवति जुहादिधातूनां प्रयोगे गौणकर्म यद्भवति तत्र प्रथमा भवति मुख्यकर्म यद्भवति तत्र द्वितीया भवति तर्हि गौः इति गौणकर्म दुग्धमिति प्रधानकर्म प्रधानकर्मणि मुख्यकर्मणि द्वितीया विभक्ति गौणकर्मणि प्रथमा विभक्ति नियम जानतु जुहादिधातूनां प्रयोगे गौणकर्मणि प्रथमा भवति मुख्यकर्मणि द्वितीया तदेव द्विकर्मकत्तु इति अस्ति द्विकर्मकत्तु इति धातुः किं नी ह्री ऋष्वः इति चतुर्णां धातूनां प्रयोगे किं भवति प्रधानकर्मणि प्रधानकर्मणि इत्युक्ते मुख्यकर्मणि प्रथमा विभक्तिः भवति गौणकर्मणि द्वितीया विभक्तिः भवति उदाहरणं पश्यन्तु रामेण अजा ग्रामं नीयते अजा नीयते नीयते इति क्रियापदेन अजा इति पदम् अभिहितं भवति अत एव मुख्यकर्मणि प्रथमा विभक्ति गौणकर्म किं भवति तथा एव द्वितीया विभक्तौ एव तिष्ठति त
विश्रामं मीयते वस्तुतः कर्मणि प्रयोगः वर्तते कर्म अपि वर्तते परन्तु अभिधानं न भवति अभिधानं कस्य भवति प्रधान मुख्यकर्मणा अभिधानम् इति भेदः ज्ञायते तर्हि किं भवति इदानीं जातम् अस्माभिः कर्तरि प्रयोगे कर्तरि प्रथमा कर्मणि द्वितीया कर्मणि कर्मणि प्रथमा भवति यदि तर्हि विकर्मकवन् इत्युक्ते उपाधिधातूनां प्रयोगे मुख्यकर्म विकर्मकटु नी ह्री कृष्व इति चतुर्णां धातुप्रयोगे मुख्यकर्मणि प्रथमं यदि एव अग्रे एतावदेव अत्यर्चितं प्रयोजककर्ता प्रयोजककर्ता शयनं करोतु शयनं करोतु इति प्रेरणां प्रदत्तं तर्हि राम इति पदम् अतः प्रयोजककर्तृकाविभक्ति प्रयोज्यकर्ता यद्वर्तते तत्र का विभक्तिः भवति द्वितीया भवति तर्हि सः अत्र प्रेरणां कः प्राप्नोति लक्ष्मणः प्राप्नोति तर्हि लक्ष्मणस्य प्रयोज्यकर्ता विभक्ति द्वितीया विभक्ति रामः लक्ष्मणः वेदं पाठयति पाठयति लक्ष्मणः प्राप्नोति तर्हि प्रयोज्यकर्तरि का विभक्ति द्वितीया विभक्ति किं पाठयति कर्मपदं किञ्चित् स्यात् वेदं पाठयति कर्मपदं तर्हि कर्म द्वितीया एतद् कर्तरिप्रयोगे एवमेव रामः लक्ष्मणेन अन्नं पाचयति कः पाचयति रामः पाचयति राम इत्यत्र प्रथमा एव अग्रे पश्यन्तु तत्र किं लक्ष्मणेन पाचयति इति वा तद् लक्ष्मणः किं प्रयोज्यकर्ता प्रयोज्यकर्तरि तृतीया विभक्ति किं पाचयति अन्नं पाचयति तर्हि अन्नम् इत्यत्र कर्मत्वात् अनभिहितं कर्म इति कारणेन तृतीया विभक्ति तर्हि इदानीम् अत्र अवधानं ददातु लक्ष्मण इति प्रयोज्यकर्ता अत्र लक्ष्मणं पाठयति इत्यत्र प्रयोज्यकर्ता लक्ष्मण एव अत्रापि लक्ष्मणेन पाठयति इत्यत्रापि प्रयोज्यकर्ता लक्ष्मण एव परन्तु विभक्तेः भेदः भवति लक्ष्मणम् इति द्वितीया विभक्ते प्रयोग लक्ष्मणेन इति तृतीया विभक्ते प्रयोग तर्हि अस्माभिः कथं ज्ञायते कदा द्वितीया विभक्ते प्रयोग कदा तृतीया विभक्ते प्रयोग इति सामान्येन एकमेव तत्र नियमम् अहं सूचयामि भवन्तः अवधानं यच्छन्तु गतिबुद्धि प्रत्यवसानार्थ शब्दकर्मा कर्मकाणामणिकर्तासनो इति पाणिना एकं सूत्रं दत्तं तत्र धातूनां कश्चन समूहः निर्दिष्टः गत्यर्थकः धातवः बुद्ध्यर्थकः गत्यर्थकः इत्युक्ते गमनं या गमनं चलनं याति इति मोशन् इति अर्थं यत् प्रददाति तादृशा ये धातवः भवन्ति तादृशानां धातूनां प्रयोगे प्रयोगकर्ता भवति तत्र द्वितीया भवति एवमेव गति बुद्धि इत्युक्ते ज्ञापयति इति प्रयोगं यदि रामः लक्ष्मणः प्रयोगे यदा प्रयोज्यकर्ता भवति तत्र द्वितीया गति बुद्धि प्रत्यवसानार्थक इति इत्युक्ते
खादति पिबति इति खादनार्थकः पानार्थकः ये धातवः भवन्ति तत्रापि प्रयोज्यकर्ता यद् भवति तत्र द्वितीयायोजितं रामः लक्ष्मणं खादयति अथवा पाययति पिबति इत्यस्य निजन्ते प्रयोगः किं भवति पाययति इति रामः लक्ष्मणं पाययति अन्यद् वाक्यं स्वीकृत्य माता पुत्रं पाययति माता पुत्रं खादयति तर्हि खादनार्थका ये धातवः भवन्ति तेषां धातूनां प्रयोगे प्रयोज्यकर्ता द्वितीया विभक्तो भवति गति बुद्धि प्रत्यवसानार्थ शब्दकर्म शब्दकर्म इत्युक्ते पठति गायति शृणोति इति धातूनां प्रयोगेपि भवति उदाहरणं तु एतदेव लक्ष्मणं पाठयति पठधातोः शब्दकर्मक एतेष् अस्य धातोः प्रयोगे प्रयोज्यकर्तरि द्वितीयागति एतेषां धातूनाम् अभावे अन्यद् यद् धातुः भवति तत्र सामान्येन कः नियमः तृतीयानि इति रामः पाचयति लक्ष्मणेन पाचयति अत्र प्रयोज्यकर्ता वर्तते परन्तु क्रिया अनभिहितम् अनभिहितम् इति कारणेन एव कर्तृकरणयो तृतीया इति नियमेन तृतीयागति रामः लक्ष्मणेन अन्नं पाचयति लक्ष्मणेन इति किं पदं वर्तते कर्तरी तृतीया भवति परन्तु अनये श्रेया न भवति तदा एव तृतीया तर्हि अत्र पञ्चम अनभिहिते कर्तरि तृतीया कर्तृपदं द्वयं वर्तते एकम् अभिहितम् एकम् अनभिहितम् अनभिहिते तृतीया अभिहिते प्रथमा नामकरणं किञ्चित् अन्यथा दत्तं प्रयोजक प्रयोज्य इति परन्तु वर्तकर्तृपदप्रयोगे अभिहितम् अनभिहितम् इति विभागेन भिन्ना भिन्ना विभक्ति अत्र अस्माभिः परिलक्षिता एवमेव द्विकर्मकधातूनां प्रसङ्गेऽपि एवमेव नियमास्ति रामः लक्ष्मणेन अजां ब्राह्मं नायेति एवम् अस्माभिः सर्वथा प्रयोज्यकर्ता कः अस्ति प्रयोज्यकर्ता कः अस्ति प्रयोजककर्तरी का विभक्ति प्रयोज्यकर्तरी का विभक्ति इति अत्र चार्ट् माध्यमेन एतावता अस्माभिः परिज्ञानं प्राप्तम् अग्रे तरामः प्रायस्य आवश्यकता नास्ति अग्रे गच्छामः कर्ता कर्म इति उभयं कारकम् अधिकृत्य चर्चितं तदनन्तरम् इदानीं वयं करणम् इति कारकविषये चर्चां करणं किं भवति पाणिनिना उच्यते साधकतमं करणं साधकतमं साधनं साधनम् इत्युक्ते इन्स्ट्रुमेण्ट् क्रियायां क्रियानिवृत्तौ यत् अत्यन्तम् उपकारकं भवति येन क्रिया झटिति एव सम्पाद्यते तत् करणं भवति इति सूत्रस्य आशयः अस्य इन्स्ट्रुमेण्ट् साधनम् इति वयं जानीमः साधनस्य किं भवति करणम् इति नाम करणे कारके तृतीया भवति इति सूत्रम् अस्माभिः पठितम् अतः उदाहरणं किं भवति रामः यानेन गच्छति यानेन इति पदं करणं पदं करणे तृतीयाविभक्ति एतदपि करणं क्रियया अनभिहितं गच्छति इति रामपदेन सह सम्बद्धं वर्तते गच्छति इति क्रियापदं राम इति पदं वदति न तु यानम् अतः एतत् करणम् अन्यच्च अनभिहितम् अनभिहिते करणे तृतीया इति नियमेन तृतीयाविभक्ति अस्तु अग्रे कारकं वर्तते सम्प्रदानम् सम्प्रदानस्य विषये सूत्रं वर्तते कर्मणा यमभिप्रैति
संप्रदानम् यम अभिप्रायति कर्ता यम प्राप्तुम् इच्छति अभिप्रायण भवति तत् संप्रदानम् भवति इति सामान्यः तर्हि उदाहरणपूर्वकम् अवगमनं कुर्मः राजा ब्राह्मणाय गां ददाति राजा ददाति ददाति इति क्रियापदेन राजा अधीत अतः प्रथमादि किं ददाति गां ददाति राज्ञः इत्युत्तमं किम् अस्ति गां गां ददाति गा दोदानेन सह कया सह संयुनक्ति ब्राह्मणेन सह ब्राह्मणम् अभिप्रयति ब्राह्मणं तत्र दातुं तर्हि अत्र दानक्रिया या वर्तते दानक्रियाया कर्मपदं गो वर्तते अस्य कर्मणः स्वीकारः यः करोति आङ्ग्लमाध्यमे रेसिपियेण्ट् इति भवति तर्हि स्वीकर्तु यः स्वीकारं करोति सः स्वीकर्तु उच्यते रेसिपियेण्ट् इति उच्यते खलु अत्र गोः स्वीकारः केन क्रियते ब्राह्मणेन क्रियते तर्हि ब्राह्मणस्य सम्प्रदानमिति न दानक्रियायां यः स्वीकर्ता भवति यः स्वीकारं करोति सः सम्प्रदानम् इति नाम्ना उच्यते तत्र सम्प्रदाने का विभक्तिः भवति चतुर्थी सम्प्रदाने इति चतुर्थी विभक्तेः प्रयोगः राजा ददाति गां ददाति इति गां कर्मपदम् अत्र स्वीकर्तुः ब्राह्मणे किं भवति चतुर्थे प्रयोगात् ब्राह्मणाय इति चतुर्थ अग्रे अपादानम् इति सोर्स् वृक्षात् पत्रं पतति पतनम् इति काचन क्रिया भवति तर्हि अस्य पतनक्रियायां यत् सोर्स् किमस्ति वृक्षात् इति वृक्षात् खलु तत्र पत्रं भवति पत्रं कुतः वृक्षात् पतति इति सूत्रं वर्तते ध्रुवमपाये अपादानम् अपाये अपाय नाम विश्लेषः विभागः विभागे सति यदा कदापि विभागः भवति द्वयोः वस्तुनोः विभागः भवति तत्र यत् सोर्स् भवति कुतः विभागः भवति कश्चन पदार्थं किञ्चित् वर्तते तस्मात् विभागः भवति तर्हि यत् सोर्स् यतः विभागः भवति तस्य अपादानम् इति नाम तर्हि अत्र पतनम् इति क्रिया विभागः तस्य पत्रं पतति पत्रस्य वियोगः विभागः कुतः भवति वृक्षात् पूर्वं पत्रं वृक्षेण सह संलग्नमासीत् इदानीं तस्य विभागः भवति कुतः विभागः वृक्षात् खलु अतः वृक्षस्य अपादानम् इति संज्ञा अपादानम् इति कारकं यदा अपादानं भवति तत्र का विभक्तिः पञ्चमी अपादाने पञ्चमी इति सूत्रम् अस्माभिः पूर्वं दृष्टं यदा अपादानं भवति तदा पञ्चमी विभक्तेः प्रयोगः तर्हि वृक्षात् पत्रं पतति इति विभागः अनन्तरम् एकं कारकमागच्छति अधिकरणं तस्य लोकेशन् पाणिनिः वदति आधारोधिकरणम् आधारः अधिकरणं क्रियायाः यः आधारः भवति यत्र क्रिया प्रचलति तस्य लोकेशन् यद्भवति तस्य अधिकरणम् इति नाम तदपि एकं कारकं तर्हि अस्मिन् अधिकरणे कारके का विभक्तिः भवति सप्तमी अधिकरणे च इति सूत्रम् अधिकरणे कारके सप्तमी विभक्तिः भवति इत्यर्थः एतदपि अधिकरणं कारकं वयं त्रिधा द्रष्टुं शक्नुमः तस्य नामकरणं वर्तते कालाधिकरणं देशाधिकरणं विषयाधिकरणम् एकम् उदाहरणमस्ति रामः रात्रौ शयति शयनम् इति काचन क्रिया क्रियायाः आधारः रात्रिर्वर्तते तर्हि रात्रि इत्यतः अधिकरणं पुनः तदपि कालाधिकरणं यतोहि कालाधिकरणम् इत्युक्ते लोकेशन् आफ् टैम् समयं सूचयति एतत् रात्रि इति शब्दं वर्तते तत् किं समयं सूचयति रात्रौ शेते अतः रात्रिकाले शेते इति कालसूचकं पदम् अत्र सप्तमी विभक्तेः प्रयोगः अन्यथा रामः प्रातःकाले व्यायामं
करोति इति यदि वाक्यमस्ति तर्हि कदा करोति प्रातः काले तर्हि प्रातः काल इति पदं किमस्ति कालवाचि कालसूचकं वर्तते तत्रापि सप्तमी विभक्ते प्रयोगः किमर्थं तत्र अधिकरणं वर्तते आधारः वर्तते कीदृश आधारः कालाधिकरणं लोकेशन् आफ् टैम् प्रातः काले पठति मध्याह्ने भोजनं करोति तर्हि मध्याह्न इति एतत् पदं किमस्ति अधिकरणं परन्तु कालाधिकरणं कालसूचकत्वात् कालाधिकरणम् इति नाम देशाधिकरणं किं भवति लोकेशन् आफ् स्टेट् देशं यत् पदं सूचयति तत् देशाधिकरणं भवति उदाहरणं किमस्ति अहं देहल्यां वसामि वसामि इति क्रियापदं वासः इति क्रिया वासस्य क्रियायाः आधारः कः देहली इति नगरं नगर्याम् एव वासः भवति तर्हि वासक्रियायाः आधारः कश्चन देशः वर्तते देहल्याम् इति देहली इति देशनाम देशस्य नाम तर्हि देहल्यां वसति देहली इति अधिकरणं तस्य देशाधिकरणम् इति अत्र विषयः पुनः विषयाधिकरणं किं भवति लोकस् अस्मिन् विषये इति उदाहरणं किमस्ति मोक्षे इच्छा इच्छा अस्ति कस्मिन् विषये मोक्षे इच्छा अस्ति मोक्षसम्बद्धेषु विषयेषु इच्छां प्रकटयति इति एतदपि अधिकरणं परन्तु कीदृशम् अधिकरणं विषयाधिकरणं विषयसम्बद्धम् अधिकरणं तर्हि अधिकरणस्य एवं त्रिधा विभागः सामान्येन अधिकरणम् इति वक्तुं शक्नुमः तत्रापि यदा कालवाचकशब्दः भवति तर्हि कालाधिकरणं देशवाचकशब्दः भवति चलि अमेरिका भारत भारते वसति अमेरिकायां वसति देहल्यां वसति गुरुकुले पठति एवं देश देशसम्बद्धा देशसूचकं पदं भवति तर्हि देशाधिकरणं कालसूचकं पदं भवति तर्हि कालाधिकरणम् अथवा विषयसूचकं किमपि अस्ति तर्हि तत्र विषयाधिकरणमिति विभागः एवमेव एतावता कारकाणां परिचयः षोडाकारकाणि कतिधा भवन्ति षोडा भवन्ति कर्ता कर्म करणं सम्प्रदानम् अपादानम् अधिकरणम् इति कारकाणि कारकाणाम् अर्थः अपि ज्ञातः पुनः कस्मिन् कस्मिन् कारके का विभक्तिः भवति इत्यपि एतावता ज्ञातं तत्र कर्मणि करणे सम्प्रदाने उपादाने अधिकरणे का विभक्ति इति तदपि न अग्रे इदानीं कारकसम्बन्धानन्तरं कारकेतरसम्बन्धाः इदानीं चर्च्यन्ते कारकेतर इत्युक्ते कारकात् इतर ये सम्बन्धाः सन्ति पदद्वयं वर्तते पदद्वयो मध्ये कश्चन सम्बन्धः अस्ति सः सम्बन्धः कारकेतरः कारकसम्बन्धः कुत्र भवति एतावता अस्माभिः ज्ञातं क्रिया पदं नामपदम् अनयोः मध्ये एव कारकसम्बन्धः भवितुमर्हति इति पूर्वम् अस्माभिः पठितं तत्रापि कारकात् इतरसम्बद्धाः सन्ति तानि इदानीं वयं पश्यामः पूर्वं वर्तते प्रथमं भावलक्षणसप्तमी अनन्तरकालः एतत् अवगन्तुम् अहम् अन्यदेकं तत्र करोमि अत्र सूचिताः सन्ति कारकेतरसम्बद्धाः प्रथममस्ति भावलक्षणसप्तमी तर्हि भावलक्षणम् इति पदस्य अर्थं किञ्चित् ज्ञातुं प्रयत्नं कुर्मः भाव अनच्च लक्षणं भावलक्षण इति पदद्वयं भाव इति किमस्ति क्रियापदं क्रियापदस्य एव भाव इति नामकरणं भवति भाव इति धात्वर्थः धातु इति क्रियापदं क्रियापदस्य एव भाव इति नाम भवति लक्षणम् इत्युक्ते किं सूचनं तर्हि अस्य किं भवति भावलक्षणम् इति पदस्य भावः लक्ष्यते येन येन पदेन भावः लक्ष्यते भाव नाम धातु क्रिया इति येन पदेन क्रिया लक्ष्यते तत् पदं किमस्ति भावलक्षणम् इत्युक्ते एकं पदमस्ति तेन पदेन अपरं पदं कीदृशं क्रियापदं लक्ष्यते इत्युक्ते सूच्यते एकेन पदेन
अपरं क्रियापदं सूच्यते इति अर्थः। तत्र किं भवति? सप्तमी विभक्ते प्रयोगः भवति। अतः एव तत्र किं भवति? भावलक्षणसप्तमी इति नामकरणम्। उदाहरणार्थम् एकं वाक्यं वाक्यवयं चर्चां कुर्मः। वाक्यमस्ति गोषु भोक्षमाणासु रामः गतः। गतः अथवा गमिष्यति इत्यपि वयं कर्तुं शक्यते। तर्हि क्रियापदं वर्तते गोषु भोक्षमाणासु इति एकं क्रियापदं, गतः अथवा गमिष्यति इति अपरं क्रियापदं। रामः गतः, गतः अथवा रामः गमिष्यति, गमिष्यति इत्येव स्वीकुर्वन्तु किञ्चित् अवगमने सौकर्यं भवति। रामः गमिष्यति, गमिष्यति इति कृतं। तर्हि आकांक्षा अस्ति कदा गमिष्यति, गमनं कदा भवति इति उच्यते गोषु धोक्षमाणासु। धोक्षमाण इति पदस्य किं भवति? दोहनम् इति, दोहनम् इति क्रिया वर्तते, तस्य ऋट् लकारस्य प्रयोगः। धोक्षमाण इति शब्दस्य दोहनं यस्मिन् काले भविष्यति तस्मिन् इति अर्थः। तर्हि धोक्षमाण इति काचन क्रिया अनया क्रियया अपरा क्रिया का वर्तते? गमिष्यति इति काचन क्रिया वर्तते। अनया क्रियया इयं क्रिया लक्ष्यते। गमनं कदा भवति? यदा भोक्षणं भवति, भोक्षणकाले गमनक्रिया भवति इति सूच्यते। तर्हि एकया क्रिया अपरा क्रिया सूच्यते। तर्हि एषा या क्रिया अस्ति सा भावलक्षणसप्तमी इति भवति। अनन्तरकाल इति को अर्थः? तर्हि पूर्वम् एतत् भवति, तत्पश्चात् अयं भवति। एतस्य समानन्तरम् अन्या या क्रिया भवति तत्र प्रदर्शनार्थम् अनन्तरकाल इति न। तर्हि एतादृशानां वाक्यानां प्रयोगः कदा कुत्र भवति? कुत्र भवति इत्युक्ते घटस्थाने शत्रुशानचौ। शत्रु इति प्रत्ययः, शानज् इति कृत्प्रत्ययः। शत्रुप्रत्ययः, शानज् प्रत्ययः सामान्येन लट् लकारे वर्तमानकाले भवति इति वयं जानीमः। यदा गच्छन्, पिबन्, पठन, पठमानः इति, यजमानः इति पदानां वयं प्रयोगं जानीमः। परन्तु एतत् एतौ प्रत्ययौ शत्रुशानज् प्रत्ययौ लट् लकारस्यापि स्थाने भवति, भविष्यत्कालेपि भवन्ति। यदा शत्रुशानज् इति प्रत्ययानां भविष्यत्काले प्रयोगः भवति, अनन्तरं तत्र सप्तमी विभक्तिः अस्ति, तदा वयं किं कुर्मः? अनया क्रियया अपरा क्रिया द्योच्यते सूच्यते इति कारणेन अत्र भावलक्षणसप्तमी इति सम्बन्धः, स च अनन्तरकालः इति अस्य सम्बन्धस्य परिज्ञानम्। अग्रिमं पश्यामः, तर्हि इतोपि स्पष्टता भवति। भावलक्षणसप्तमी पूर्वकालः। वाक्यं वर्तते रामे वनं गते सति दशरथः खिन्नः अभवत्। तर्हि अभवत् इति क्रियापदं, खिन्नः अभवत्, दुःखितः अभवत् इति अर्थः। तर्हि अभवत् इति क्रियापदं कदा भवति? गते सति अभवत्। कदा अभवत्? रामगमनानन्तरं। तर्हि रामगमनं किं सूच्यते? अभवत् इति क्रियां सूच्यते। तर्हि अत्रापि एका क्रिया, अत्रापि एका क्रिया, अनया क्रियया एषा क्रिया सूच्यते। परन्तु अत्र सम्बन्धः कीदृशः वर्तते? पूर्वं किं भवति? एषा क्रिया सम्पन्ना भवति, अनन्तरम् एषा क्रिया भवति। अतः अत्र पूर्वकालसम्बन्धः, पूर्वकालः तदर्थमेव अत्र प्रत्ययः का वर्तते? गते इति सप्रत्ययः। सप्रत्ययस्य सदा कदा प्रयोगः भवति? भूतकाले प्रयोगः भवति। रामे गते गमनं यदा भवति तदनन्तरं दशरथः खिन्नः अभवत्। अनेन, अनया क्रियया एषा क्रिया जाप्यते, परन्तु पूर्वम् एषा क्रिया सम्पन्ना भवति, अनन्तरम् एषा क्रिया भवति। अनयोः द्योतकत्वात् भावलक्षणसप्तमी इति, तस्य पूर्वं समाप्तिं गच्छति इति कारणेन पूर्वकालसम्बन्धः। तर्हि पूर्वकाल अनन्तरकाल इति विभागः कथं भवति? यदि कप्रत्ययस्य प्रयोगः भवति तर्हि पूर्वकालः,
यदि शत्रु शानस प्रत्ययस्य घृट लकार स्थाने प्रयोग भवति तर्हि अनंतरकार तत्र उच्यते कृतांत पदेन भवति तर्हि पूर्वकाल शत्रुशान तत्र उच्यते स्थाने शत्रुशानचो भवति तर्हि अनंतरकार अग्रिमं भवति समान काल इति अत्र पश्यन्तु भावलक्षण सप्तमी समान काल उदाहरणं वदति रामे वनं गच्छति सीता अनुसरति गच्छति इति क्रिया अनुसरति इति क्रिया तर्हि अत्र गच्छति इति क्रियायाः विश्लेषणं किं दमधातु लट्लकार प्रथम पुरुष एकवचनं वा न तत् नास्ति अत्र गच्छत् इति शतप्रत्ययान्तं सप्तमे विभक्तौ एकवचनम् यदि वयं तत्र पदविश्लिका विश्लेषिका मध्ये पश्यामः तर्हि गच्छति इति प्रदस्य त्रिधा विश्लेषणं प्राप्नुमः तत्र द्वितीयं तृतीयं भवति एतत् गम् इति गच्छत् इति प्रातिपदिकं तत्र गम् इति धातु शत्रुप्रत्यय तत्र सप्तमी विभक्तौ एकवचनं पुल्लिङ्गे नपुंसके इति द्विधा विश्लेषणं प्रददाति तदत्र स्वीकृतं वर्तते तर्हि तस्मिन् काले गमनक्रिया भवति अनुसरणक्रिया भवति उभयं कदा भवति सहैव भवति रामे वनं गच्छति यदा रामः वनं प्रति गच्छति तदा एव सीता अनुसरति सीतायाः अनुसरणं कदा भवति रामगमनं यदा भवति तदा एव भवति इत्युक्ते क्रियाद्वयं वर्तते गमनम् अनुसरणम् उभयमपि समाने एव काले भवति अतः समानकाल इति सम्बन्धः पुनः किं भावलक्षणसप्तमी इति सप्तमी विभक्ते प्रयोगः अस्ति इति कारणेन अनेन एषा क्रिया ज्ञापते यदि रामस्य गमनम् एव न भवति तर्हि सीता किमर्थम् अनुगच्छति तर्हि रामगमनेन सीतायाः अनुसरणम् उच्यते अतः एव अनयो मध्ये भावलक्षणसप्तमी इति सम्बन्धः स च समानकालः उभोपि सहैव युगपद्गच्छत इति कारणेन समानकालः इति तर्हि भावलक्षणस्य त्रिधा प्रयोगः वर्तते पूर्वकाल अनन्तरकाल समानकाल इति अग्रे भवति पूर्वकाल इति विषये तर्हि अम्बामहोदये अनुवर्तयामः वा इतः Yes, I think we can continue next time. Okay? ठीक है. So Friday, शुक्रवार को करेंगे फिर से हम आगे. ठीक है? Okay. इदानीम् अत्रैव समापनं कुर्मः. अभी किसी को कुछ प्रश्न है तो पूछ सकते हैं. अनुषा फणिश्री सरस्वती एंड वी ऑल्सो हैव पवन कुमार मलय अर्जुन अमृता इफ एनीबडी हैज एनी क्वेश्चंस यू मे आस्क और यू मे सेंड द क्वेश्चंस सो दैट वी कैन कवर देम ऑन Friday and next class, okay? Okay. Right now, if there are no questions, then we will take them up on Friday. Okay. ठीक है समापन करिए फिर. ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्ति शान्ति शान्तिः सर्वेभ्यो नमः.